नमः सर्वेभ्यः। गतकक्षायाम् अस्माभिः द्वन्द्वसमासस्य सूत्राणि आरब्धानि। तत्र द्वित्राणि सूत्राणि अस्माभिः पठितानि। अधुना अग्रिमाणि सूत्राणि वयं संक्षेपतः पश्यामः। एकवारं पुनः आवर्तनं करोमि। चार्थे द्वन्द्वः इति सामान्यं सूत्रं वर्तते। चार्थे द्वन्द्व नाम चकारार्थे समासः भवति। चकारस्य के अर्थाः इति कृत्वा अस्माभिः चत्वारः प्रकाराः दृष्टाः च इत्यस्य। तेषु अपि मुख्यत्वेन च इत्यस्य समासः कुत्र भवति इति चेत् समाहारे भवति, तथा च इतरेतर योगे समासः भवति। समुच्चयः तथा अन्वाचय इत्यस्मिन् अर्थे तु समासः न करणीयः, वाक्यमेव तत्र अपेक्षते। इतरेतरयोगः तथा समाहारे समासः भवति इति दृष्टम्। ततः एतं सूत्रम् अस्माभिः त्यक्तम् अस्ति। अहं पुनः एतस्य उपरि विवेचनम् अनन्तरं करोमि। राजदन्तादिषु परम् अत्र उभयपदार्थः प्रधानः अयं समासः वर्तते, द्वन्द्वसमासः इति कृत्वा यदि उभयत्र प्रधानता वर्तते चेत् कस्य पदस्य प्राक् प्रयोगः कर्तव्यः इति कदाचित् प्रश्नः मनसि उदेति। तन् प्रश्नं निवारयितुम् इमानि सूत्राणि अधुना दीयन्ते। राजदन्तादिषु परम् इति एकं सूत्रम् अस्ति। एतत्तु विशिष्टशब्दानां कृते राजदन्तादिगणे ये शब्दाः पठिताः भवन्ति, यद्यपि तेषां पूर्वप्रयोगः भवेत् किन्तु परं भवति इति। उदाहरणं किं दीयते? दन्तानां राजा इत्यत्र किं भवेत्? दन्तराजः इति भवेत्, किन्तु तथा न भवति। राजदन्तः इति शब्दः तत्र प्रसिद्धः। तथैव राजविद्या, राजानां विद्या इति राज्ञां विद्या इति अर्थं न कृत्वा विद्यानां राजा इति कर्तुं शक्यते। तथैव गुह्यानां राजा इति विग्रहः भवति अस्मिन् गणे पठितत्वात् इति एकम्। तत्रैव तैः उक्तं धर्म अर्थ इत्यस्मिन् विषये अयं नियमः नाम विपरीतम् अपि शक्यते। अर्थकामौ इति अपि शक्यते, धर्म अर्थौ इत्यपि शक्यते। तत्र तु वार्तिकेन अयं नियमः एतत् क्रियते। अग्रिमं सूत्रमस्ति पूर्वनिपातनं कस्य भवेत्, प्राक्प्रयोगः कस्य भवेत्। तस्य कृते एकं सामान्यसूत्रमस्ति द्वन्द्वे घी। घी इत्यस्य कः अर्थः? ह्रस्व इकारान्तशब्दः, ह्रस्व उकारान्तशब्दः इति स्मर्तव्यं घी शब्देन। द्वन्द्वे नाम द्वन्द्वसमासमध्ये घी संज्ञं ह्रस्व इकारान्तं वा ह्रस्व उकारान्तं तस्य किं भवेत्? पूर्वं स्यात्, तस्य पूर्वप्रयोगः भवेत्। जी, प्रष्टव्यं वा किमपि? In the previous one for the Rajadanta, how will I know if it is like, how can I differentiate between that Rajnyam Indraha, Rajendraha, right? Raja Indraha. Like that. Raja Dutaha, Rajnyam Dutaha, Raja Dutaha. No, how can I differentiate between Rajadanta and the Rajaduta? राजदन्तः राजदूतः। राजदन्तः इत्यत्र अयं गणः वर्तते। तस्मिन् गणे ये शब्दाः भवन्ति तेषां परप्रयोगः भवितुम् अर्हति। नाम तस्मिन् गणे ये शब्दाः सन्ति तेषां ज्ञानं भवेत्, तदेकम्। अथवा कस्य पदस्य प्रधानता अस्ति तस्य उपरि अपि समासः भवति खलु। राजदूतः इत्यत्र कस्य पदस्य प्रधानता वर्तते? दूतः। यदा वयं I thought it was Raja, sorry. सो राजदूतः आगच्छति इति वदामश्चेत् राजा नागच्छति,
दूतः आगतः Mhm. इति Correct. कृत्वा उत्तरपदस्य प्रधानता वर्तते इति कृत्वा सः तत्पुरुषः इति। अस्तु पुनः अत्र आगच्छामः। द्वन्द्वे घी इति सूत्रं वर्तते। घी इत्यस्य अर्थः रस्व इकारान्त रस्व उकारान्त शब्दः। अधुना अर्थः स्पष्टः स्यात्। द्वन्द्वे नाम द्वन्द्वसमासमध्ये घी संज्ञं नाम रस्व इकारान्तं वा रस्व उकारान्तं यः शब्दः सः पूर्वं स्यात् सः पूर्वं भवेत्। अत्र हरि तथा हर इति शब्दद्वयं। तत्र हरि शब्द रस्व इकारान्तः अस्ति, हर शब्द तत्र रस्व इकारान्तः अपि नास्ति, रस्व उकारान्तः अपि नास्ति इति कृत्वा अस्य घी संज्ञा नास्ति हर शब्दस्य। यदि तादृशं पदद्वयम् आगच्छति यत्र एकं पदं घी संज्ञकम् अस्ति, अपरं पदं घी संज्ञकं नास्ति, तदा किं कर्तव्यं? यद् घी संज्ञकम् अस्ति तस्य प्राक् प्रयोगः हरिहरौ इत्येव समासः क्रियते। इति भवति। एतदभूत्। अस्तु, पुनः अग्रे कदाचित् प्रश्नः मनसि उदीयात्। यदि तत्र पुनः पदद्वयमस्ति, पदद्वयमध्ये घी-संज्ञकं पदमेव नास्ति चेत् किं कुर्मः? तत्र समानस्वरत्वमपि अस्ति चेत् किं कुर्मः इति प्रश्नः यदि संभवति। यदि दोनों में समान स्वर है और जब दोनों में भी घी संज्ञा ही नहीं है, रस्व इकारांत भी नहीं है, रस्व उकारांत भी नहीं है, तब क्या करे? तस्य कृते अग्रिमं सूत्रं वदति अजाद्य दन्तम् अजादि अदन्तम् इति अस्य विग्रहः। अजादि संधि विच्छेदः, अजादि नाम स्वरादि इति लिखितव्यः, स्वरादि। अदन्तं नाम किम्? अकारान्तः। यः शब्दः अजादि वर्तते नाम स्वरेण आरब्धः भवति, अदन्तं नाम अकारेण निमिषमिकम्। यः यः शब्दः स्वरेण आरभ्यते तथा अकारेण समाप्तिं याति, तादृशस्य शब्दस्य प्राक् प्रयोगः भवेत्। उदाहरणं किम्? एष कृष्णौ इत्यत्र एष शब्दः अजादि वर्तते नाम स्वरेण तस्य आरम्भः अस्ति, अदन्तमपि अस्ति, अकार श मध्ये अ अस्ति इति कृत्वा अयं शब्दः प्राक् भवेत्, पूर्वं भवेत् इति अर्थः। कृष्णः शब्द तत्र केवलम् अदन्तत्वम् अस्ति किन्तु अजाद्यत्वं नास्ति इति कृत्वा तस्य प्राक् प्रयोगः न शक्यते इति एकः प्रश्नः सञ्जातः। अग्रिमः इतोपि यदि प्रश्नः भवति यत् उभयत्र अकारान्तत्वम् अस्ति तदा कः किं प्रयोगः पूर्वं भवेत्? पूर्वं पदं किं भवेत् इति चेत् उच्यते अल्पाच्तरम्। अल्प अच्तरम् नाम किम्? यत्र अल्प नाम न्यून, अच् नाम स्वरत्वम् अस्ति, यत्र न्यूनस्वरयुक्तं पदं वर्तते तस्य प्राक् प्रयोगः। उदाहरणं किम्? कृष्णार्जुनम्। कृष्ण प्लस अर्जुनम्। कृष्ण इति एकं पदमस्ति, अर्जुनम् इति अपरं पदमस्ति। कृष्ण वस्तुतः अत्र किं भवेत्? तैः किम् उक्तम् आसीत्? अजाद्यदन्तम् नाम यत् पदम् अजादि वर्तते अदन्तं च वर्तते तादृशं पदं किम्? अर्जुनम् इति अजादि वर्तते, स्वरादि वर्तते, पुनश्च अन्तकेन भवति, अकारेण भवति इति कृत्वा यत् अजाद्यदन्तं वर्तते तत् पूर्वं स्यात् इति प्रश्नः उदीयात्। तस्य कृते उच्यते न, तथा न। अल्पाचतरम् यत्र न्यूनस्वरत्वं वर्तते तत्पदं प्राक् भवेत्। यथा अपरम् उदाहरणं दीयते शिव केशवौ इत्यत्र शिव केशवौ, शिव इति न्यूनस्वरयुक्तं पदं तत्पदं पूर्वं भवेत् इति जातम्। तथैव व्यास वाल्मीकिः समासः भवति चेत् व्यास वाल्मीकि
इति अल्पाचतरत्वम् इत्यनेन व्यास इति शब्दः पूर्वं भवेत्। यद्यपि वाल्मीकि महर्षि व्यासात् प्राक् समुत्पन्नः तथापि अल्पस्वरत्वम् अस्ति इति कृत्वा व्यास इति शब्दस्य एव प्राक् प्रयोगः इति एकम्। पुनश्च तत्र वार्तिकानि सन्ति, कानिचन वार्तिकानि। तत्र वार्तिकम् आश्रित्य किं भवति, भीम अर्जुन युधिष्ठिर इत्यत्र क्रमम् आश्रित्य अपि वार्तिकेन रूपं प्रचलति। युधिष्ठिर इति ज्येष्ठ भ्राता वर्तते इति कृत्वा तस्य प्राक् प्रयोगः शक्यते। अन्यथा भीमार्जुन युधिष्ठिरः युधिष्ठिराः इति अपि शक्यते। ज्येष्ठभ्राता यदि वक्तव्यः चेत् युधिष्ठिरः प्रथमम् आनेतुं शक्यते इति अग्रिमं सूत्रमस्ति। पिता मात्रा इति सूत्रं वर्तते। इदं वस्तुतः अस्मिन् प्रकरणे इदं सूत्रं तैः मध्ये एव योजितं वर्तते। तस्य अत्र तथा प्रयोजनं नास्ति। यतोहि किं भवति, एकशेषद्वन्द्वः तथा अयम् एकशेषद्वन्द्व इति अष्टाध्यायी मध्ये इदं प्रकरणं नायाति। एकशेषवृत्ति इत्यनेन अत्र किम् उच्यते, पिता मात्रा मात्रा सह उक्तौ पिता वा शिष्यते, माता च पिता च पितरौ माता पितरौ। वस्तुतः यदा द्वन्द्वं कुर्मः तदा माता च पिता च रूपं भवेत् माता पितरौ इति। किन्तु यदा एकशेषः क्रियते, एकशेषः यदा क्रियते तदा केवलम् एकं पदमेव अवशिष्यते। उदाहरणं किं, समानमेव उदाहरणं, माता च पिता च पितरौ इति एकशेषः वर्तते। यदा द्वन्द्वं कुर्मः माता पितरौ इति शिष्यते। यदा एकशेषः क्रियते तदा पितरौ इति शिष्यते। यत्र किञ्चित् भेदः वर्तते, तस्मिन् विषये किञ्चित् पश्यामः। अनन्तरम् एकशेषविषये अहम् अन्ते वदिष्यामि। एतत् सूत्रं साधयामि। अहं पूर्वम् उक्तवान् एतत् त्यक्तम् आसीत् इदं सूत्रम्, अधुना तत् पुनः साधयामः। द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् येषां द्वन्द्वः एकवत् भवति। अधुना प्राणी तूर्य सेना अङ्गानाम् एतेषां किं भवति, द्वन्द्वः भवति, सः एकवद् भवति, सिङ्गुलर् भवति, नपुंसकलिङ्गत्वं भवति। समाहारद्वन्द्वस्य इदं सूत्रं वर्तते। अत्र समाहारः एव भवति। उदाहरणं किं, पाणिद्वयं पादद्वयं, पाणी पादौ इति द्विवचनान्तशब्दाः अत्र सन्ति। पाणि इत्यपि द्विवचनं, पादौ अपि द्विवचनं। तेषां समाहारः यदा क्रियते तदा पाणिपादम् इत्येव रूपं भवति। स्मरणीयम् एतत्। अस्तु, तथैव पाणिपादः इति कदापि न शक्यते। यतोहि पाणि इत्यत्र एकः समूहः वर्तते, पादम् इत्यत्र अपरः समूहः वर्तते। तेषां यदा समाहारः क्रियते तदा सः एकवद् भवति, तत्र नपुंसकत्वं च भवति इति स्मर्तव्यम्। तथैव मार्दङ्गिकवैणविकं च मार्दङ्गवैणविकम् इत्यत्र विग्रहः कथं, मार्दङ्गिकाः वैणविकाश्च। मार्दङ्गिकाः नाम किं, ये मृदङ्गं वादयन्ति ते। तथैव वैणविकाः नाम किं, ये वीणां वादयन्ति ते। तेषां समूहः तत्र त्रयं वा भवतु, चत्वारः वा भवतु, यत्किमपि तेषां समूहः यदि अस्ति, समूहे अथवा समाहारे नित्यम् एकवचनत्वं तत्र भवति इति कृत्वा मार्दङ्गवैणविकम् इति समूहे अर्थे अयं समासः कृतः, द्वन्द्वसमासः कृतः। तथैव अधुना रथिकाश्वारोहं, रथिकाः अश्वाः गजाः रोहाः आरोहाः इत्यादिकं सर्वमपि तेषां यदि समाहारः क्रियते चेत् पुनः किं भवति, रथिकाश्वारोहम्
अस्य नियमविषये मया पूर्वमेव उक्तमासीत् यदा समाहारं कुर्मः तत्र जातवैरत्वं यदि अस्ति तत्र समाहारद्वन्द्वः भवति। लघुसिद्धान्तमध्ये सर्वाण्यपि सूत्राणि न प्रदत्तानि, कौमुद्यां तत्र अपराणि सूत्राणि अपि वर्तन्ते। प्रथमः नियमः मया उक्तः आसीत् यत्र जातवैरत्वम् अस्ति, ये बाल्यात् नाम मूषक मार्जार इत्येषां यथा जातवैरत्वं भवति तत्र तत्र निश्चयेन किं कुर्मः, समाहारद्वन्द्वं कुर्मः इति एकः नियमः उक्तः। द्वितीयः नियमः उक्तः आसीत् यत्र शरीराणाम् अवयवाः भवन्ति, यथा पाणिपादं शरीरस्य अवयवाः, तेषां समूहः यदि वक्तव्यः अस्ति चेत् पुनः किं क्रियते, समाहारः क्रियते। पुनश्च तृतीयः नियमः उक्तः आसीत् यत्र साहचर्यं वर्तते, नित्यं साहचर्यं वर्तते, यथा गुडतिलाश्च, गुडश्च तिलाश्च गुडतिलं तिलगुडम् इति उक्तमासीत्। साहचर्ये तत्र किम् उक्तम्, अयं समाहारद्वन्द्वः। पुनश्च अनेन सूत्रेण किं क्रियते, प्राणी वा भवतु, क्षुद्रजन्तवः मया उक्तं, युकाश्च युकाश्च लिक्षाश्च युकलिक्षम् इति एकम् उक्तमासीत्। तूर्यसेनाङ्गानां, सेना अंग यदि भवति, यथा रथाः इति रथिकाः, अश्वाः, गजाः इति सेनानां अंगानि सन्ति इति कृत्वा तत्रापि किं भवति, अयं समाहारद्वन्द्वः भवति इति। इति अपरम् एकं सूत्रम्, अन्तिमं सूत्रं। हाँ जी, जी। So samahar dvandva always napusakalinge, the samasta pada will be always in napusakalingam. सर्वदा नपुंसकलिंगे एकवचने भवति। अन्तिमं सूत्रम् अस्य प्रकरणस्य, द्वन्द्वप्रकरणस्य लघुसिद्धान्तकौमुद्याम् इदम् अन्तिमं प्रदत्तं वर्तते। द्वन्द्वाच्युदशहन्तात् समाहारे, अत्र किञ्चित् एवम् उच्यते, चकारान्तात् दशहन्तात् च द्वन्द्वात् टच् स्यात् समाहारे। उच्यते टच् प्रत्ययः अन्ते भवति। कदा भवति टच् प्रत्ययः, टच् प्रत्ययस्य आकारः अवशिष्यते। कदा उच्यते, यदि चकारान्त कोऽपि शब्दः अस्ति, अथवा दकारान्तः अथवा शकारान्तः अथवा हकारान्त कोऽपि शब्दः वर्तते, तदा द्वन्द्वसमासे समाहारद्वन्द्वमध्ये किं भवति, टच् प्रत्ययः भवति। उदाहरणं किं, वाक् च त्वक् च। अत्र वाक् इति शब्दः कस्मिन् वाच्, वस्तुतः मूलरूपं तस्य वाच् त्वच् इति वर्तते। च वर्गान्ते इदं पदम्, अत्र वाच् त्वच् इति करोमि। वस्तुतः यदा रूपं चालयामः तदा तत्र वाच् इति न भवेत्, वाच् वाक् इति भवेत्। तथैव त्वच् इति मूलरूपं वर्तते। प्रथमामध्ये यदा कुर्मः तदा वाक् भवति इति कृत्वा वाक् एव स्थापयामि, किन्तु मूलरूपं भवद्भिः स्मर्तव्यं, तावदेव। अयं वाक् शब्द चकारान्तः वर्तते। तथैव त्वक् शब्द पुनः कीदृशः वर्तते, तकारान्तः एव वर्तते। इति कृत्वा अत्र किं कुर्मः, अयं प्रत्ययः कुर्मः, किं, टच् प्रत्ययः। प्रक्रियां लिखामि वा, प्रक्रियां लिखित्वा प्रदर्शयामि। अत्र पुनः डुप्लिकेट् करोमि। अत्र किम् उक्तं तैः, वाक्च त्वक्च यदि चकारान्त शब्दः वर्तते चेत् किं कुर्मः, तत्र वाक् त्वक् इत्यत्र टच् प्रत्ययः क्रियते। टच् प्रत्ययस्य किम् अवशिष्यते, आकारः एव अवशिष्यते। एतत् सर्वं तेषाम्
एतदभूत् अकारः आनीतः। अधुना यदा अकारः त्वक् मध्ये युज्यते तदा किं रूपं भवति? त्वच एवं शब्दः निर्मीयते। वाक् त्वच। मूलरूपं प्रति गच्छामि। वाक् त्वच। अधुना त्वक् शब्दः नपुंसकलिङ्गे वर्तते। अयं समाहारे किं भवति? नपुंसकलिङ्गत्वं भवति। नपुंसकलिङ्गत्वम् आनेतुम् अम् प्रत्ययः भवति। अम् प्रत्ययः यदा ऐड् क्रियते अमि पूर्वम् इत्यनेन अम् वाक् त्वचम् इति रूपम् अस्य निर्मीयते। एवमेव प्रक्रिया अग्रिमेषु उदाहरणेषु भवति। त्वक् च स्रज् च। अत्र जकारान्त नाम जकारः च वर्गे आयाति। च वर्गान्त अयं शब्दः वर्तते इति कृत्वा अत्र पुनः अयं टच् प्रत्यय नाम अकारः भवति। अकारेण तत्र वाक् च त्वक् च एतत् न दृश्यते खलु? अधुना दृश्येत। अनेन सूत्रेण अयं प्रत्ययः भवति टच्। तस्य अकारः अवशिष्यते। अकारः चकारमध्ये गच्छति। वाक् त्वचम् इति नपुंसकलिङ्गे तत्र किं भवति? रूपं भवति। तथैव त्वक् च स्रज् च त्वक् स्रजम् इति रूपं भवति। शनि च दृशदं च। शनि दृशदं न भवति, दृशत् इति शब्दः दकारान्तः शब्दः अयम्। तत्र किं भवेत्? अकारः भवेत्, टच् प्रत्ययः भवेत्, तेन रूपं साध्यते इदं शमेदृशम् इति एकम्। तथैव वाक् च ट्विच् पुनः ट्विट् इति शब्दः षकारान्तः वर्तते। ट्विष् इति शब्दः वर्तते। षकारान्तः अस्ति इति कृत्वा तत्र पुनः टच् प्रत्ययः क्रियते। अकारः आगच्छति। वाक्त्विषम् इति रूपं भवति। छत्रं च उपानः हकारान्त शब्दः वर्तते। प्रत्येकस्य उदाहरणं दत्तं। च वर्गान्तस्य उदाहरणं दत्तं प्रथमं वाक् च त्वक् च। ततः दकारान्तस्य उदाहरणं दत्तं शमे च दृशच्च। षकारान्तस्य उदाहरणं प्रदत्तं वाक् च ट्विश्च। तथा आकारान्तस्य शब्दं रूपं दत्तं छत्रं च उपानः च। छत्रोपानः इति तच् प्रत्ययः कृत्वा रूपाणि प्रदत्तानि। एतत् एतावता इदं जातम्। अग्रिमं तत्र उच्यते समाहारे किं? समाहारे इत्येव किमर्थं भवेत्? यदि इतरेतर कुर्मश्चेत् किं भवति इति प्रश्नः यदि अस्ति चेत् इतरेतर मध्ये किं भवति? नपुंसकलिङ्गत्वं न भवति। तथा च किं भवति? तत्र वचनभेदः भवति। समाहारे सर्वदा नपुंसकलिङ्ग एकवचनं भवति। इतरेतर मध्ये सर्वदा द्विवचनम् अथवा बहुवचनं भवति। प्रावृच्च शरच्च। अत्र यदि समाहारे इति पदम् अस्मिन् सूत्रे न स्थाप्यते चेत् अत्र किं भवति? प्रावृट् शरदौ इति रूपं भवति। समाहारे इति पदं नास्ति चेत् तत्रापि किं भवेत्? प्रावृट् शरदम् इति अनिष्टं रूपं भवेत्। तद्वारयितुं तैः समाहारे इति पदं सूत्रे स्थापितम् इति अर्थः। इदं जातम्। What is the meaning of pravrut? प्रावृट् इत्यस्य अर्थः निमेषमेकम् अहमपि पश्यामि। प्रावृट् इत्यस्य मेघविशेषः इति किञ्चित् मन्ये। एकनिमिषम्। इदं वाक्च त्वक्च इत्यस्य वाणी और त्वचा ऐसा अर्थ दिया है। त्वक्च स्रक्च
स्वक्स्रजम् इति त्वचा उन्मादा इति अर्थः। शनि च दृशच्च, शनि वृक्ष तथा पत्थर का समुदाय, दृशद मतलब पत्थर। उसके बाद वाक्च ट्विच, वाक्विशम वाणी और कांति, ट्विश मतलब कांति। वैसे ही छत्र प्लस उपानः छाता और जूता इति अर्थः। उसके बाद हमारा बचा शरद, शरद ऋतु, प्रावृत च शरद च, प्रावृत मतलब वर्षा, करेक्ट, वर्षा काल। मेघ संबंधी मैंने बोला लेकिन वर्षा काल, वर्षा इति अर्थः प्रावृत इत्यस्य। अधुना मया एकशेष वृत्तिविषये किञ्चित् वक्तव्यमस्ति। एतत् निष्कासयामि। एकशेषविषये अत्र पिता मात्रा इति सूत्रम् अस्माभिः पूर्वं दृष्टम्। तत्र किम् उक्तमासीत्? पिता च माता च, माता च पिता च माता पितरौ इति एकं दृष्टम्। अधुना एकशेष पञ्चवृत्तिमध्ये एकशेषवृत्तिं भवति। तत्र एकशेषः वस्तुतः समासः न, अयं केवल समास एव दृश्यते, किन्तु विग्रहं वाक्यं समासवत् दृश्यते, समासः अनेन न क्रियते। यथा रामश्च रामश्च एक एव अवशिष्यते, रामौ इति पदं भवति। रामश्च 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 रामाः। यदा सुबन्तप्रकरणं पठामः तत्र इतोपि स्पष्टता आयाति। अस्तु, अधुना अयम् एकशेषः समासः किमर्थं न उच्यते? अष्टाध्याय्याम् अस्य समास अधिकारे एकशेषः न आगच्छति। पुनश्च एकस्य शेषः एकशेषः द्वयोः पदयोः मध्ये एकः एव शिष्यते, तेन उभययोः अर्थः बुध्यते। उदाहरणं किं? रामश्च रामश्च रामश्च, त्रिवारम् अयं रामशब्दः प्रयुक्तः, किन्तु अन्ते गत्वा अन्ते एक एव अवशिष्यते, रामशब्द एव अवशिष्यते, न तु राम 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 रामाः इति। लैक् राम लक्ष्मण भरत शत्रुघ्नाः इत्यत्र सर्वाण्यपि पदानि भवन्ति, अत्र तथा न भवति। एकशेषमध्ये एकः एव शिष्यते, अन्यानि सर्वाणि पदानि लुप्यन्ते। रामः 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 इज इक्वल टू रामाः। अदर थ्री वर्ड्स आर ड्रॉप, दैट इज कॉल्ड एकशेष। तत्र केचन इमे नियमाः आवश्यकाः स्मर्तव्याः। पुल्लिंग स्त्रीलिंग, if it's there two Ramah, that means Ramau avashishyate. So that is how when we say Ramah, Ramau, Ramaha, we means Ramah singular, Ramah, Ramau means Ramau means Ramah, Ramah cha. वयं रामः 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 इत्यस्य अर्थः रामश्च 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 इति। तीन राम या तीन से अधिक भी हो सकते हैं। ये जल्दी 10 मिनट में समाप्त करता हूँ। एकशेष अस्य सामान्य नियमाः सन्ति। पुल्लिंग स्त्रीलिंगयोः प्रयोगे पुल्लिंगं शिष्यते, पुल्लिंग शब्दः एव अवशिष्यते। उदाहरणं किं? हंसश्च हंसी च। अत्र यदि एकशेषः यदि कर्तव्यः किम् अवशिष्येत? पुल्लिंग रूपम् अवशिष्येत। तेन किं भवति? हंसौ एकं पदं लुप्यते, हंसे इति पदं लुप्यते। नियमः वर्तते पुल्लिंगम् अवशिष्यते। यदि एकशेषः न कुर्मश्चेत् तदा तु हंस हंसौ हंसी हंसौ इति शिष्येत। तथैव सिंहश्च सिंही च किम् अवशिष्येत? पुल्लिंगमेव अवशिष्येत, सिंहौ। तथैव सर्वत्र सर्वेषु उदाहरणेषु ज्ञातव्यम्। स्त्रीलिंग पुल्लिंग यदि समास मध्ये समासः क्रियते, शब्द मध्ये समासः क्रियते चेत् पुल्लिंगत्वम् अवशिष्यते इति प्रथमः नियमः। अवगतम्? पतिश्च पत्नी च is going like पत्यौ.
पति इति अवशिष्येत। पति। हम्म, नामपदं सर्वनाम्नः तत् एतत् युष्मद् अस्मद् इति अनयो इति एतेषां प्रयोगे सर्वनाम एव शिष्यते। सरलः नियमः, यदि भवन्तः नाउन् यूज कुर्वन्तः भवन्ति तथा च प्रोनाउन् यूज कुर्वन्ति तदा प्रोनाउन् एव अवशिष्यते, नाम न अवशिष्य। उदाहरणं किं? रामश्च सः च। अत्र किं कुर्मः? सर्वनाम यदस्ति तस्य द्विवचनम् उपयुज्य तेन किं भवति? रामः एकं सः एकं मिलित्वा द्विवचनं साधयामः तौ इति। सः इति सर्वनाम आसीत्, तत् सर्वनाम्ना तौ इति पदम् अवशिष्यते। रामश्च त्वं च इति यदा वयं वक्तुम् इच्छामः तदा किम् अवशिष्येत? त्वम् इत्यस्य द्विवचनं युवाम्। युवाम्। अथवा रामश्च अहं च किं वदामः? आवाम्। आवां गच्छामः, गच्छावः इति। आवां नाम रामः भवेत्, अपरं किमपि नाम भवेत्, सः च अहं च इति, आवाम् इति। तृतीयः नियमः सरलः अस्ति, अत्र अधिक। हाँ जी मीरा जी। In that ekavashishya, is that what you called it? एकः ekashesha. एकशेष Ekashesha. प्रसिद्धं। This is not samasa. This is just you won't have vigraha vakya. Is this samasa or no? According to Panini ji, the ekashesha adhikara doesn't come in samasa prakarana. So he doesn't call this samasa as a ekashesha samasa. But other acharya, because the prayoga is frequently used, so they just, it looks like a samasa. That's why they call this is samasa, ekashesha samasa. समास के जैसे दिखता है इसलिए उसको समास बोलने लगे। ओके। तृतीयः नियमः अपि इतोपि सरलः वर्तते। तत् आदिभिः सह प्रयोगे युष्मदस्मदोः शिष्येते। नाम किम? यदि अभी अपने पास कितने सर्वनाम हैं? 3 सर्वनाम हैं। कौन कौन से? तत् सर्वनाम है, त्वम के लिए युष्मत् सर्वनाम है, अहम के लिए अस्मत् सर्वनाम है। इनका यदि वाक्य में प्रयोग कर रहे हैं इनमें से कोई, तो कौन सा अवशिष्ट रहना चाहिए? तो उसके लिए उदाहरण एक एक देखते हैं। सह च त्वम च, ऐसा करना है। सह च त्वम च, ही एंड यू। तो इन दोनों का द्विवचन यदि यूज करना है, हम कौन सा वाला द्विवचन यूज करेंगे? जो पर आता है, इन द सेंस यदि उत्तम पुरुष के बीच में और मध्यम पुरुष के बीच में यदि समास हो रहा है तो वहां हमेशा मध्यम पुरुष का द्विवचन वगैरह आएगा। जैसे कि सह च त्वं च युवाम तत्र तव इति न वदामः। एतत् जातं। तथैव यदि उत्तम पुरुषस्य तथा प्रथम पुरुषस्य यदि समासः अस्ति, एषः इति प्रथम पुरुषः, अहम् इति उत्तम पुरुषः, किम् अवशिष्येत? सर्वदा उत्तम पुरुष एव अवशिष्येत। एषः च अहं च आवाम् इति वदामि। अस्तु, एतद् अभूत् प्रथम पुरुष विषये तथा युष्मदस्मत् प्रयोगे। अधुना युष्मद् प्रयोग मध्ये तथा अस्मद् प्रयोग मध्ये किम् अवशिष्येत इति प्रश्नश्चेत् पुनः उच्यते तत्र तु अस्मत् शब्द एव अवशिष्यते, नाम उत्तम पुरुष एव अवशिष्यते। त्वं च अहं च आवाम् इति, है ना? तो इतना सरल था। अयं प्रकार लघु सिद्धांत कौमुद्यां न अस्ति, किन्तु अस्माभिः ज्ञातव्यः प्रयोग समये यथा कथं प्रयोगं कुर्मः इति चेत् एकशेष समासेन इदं किञ्चित् ज्ञातव्यं भवति। पिता च माता च इति एकशेषस्य एकमेव सूत्रं प्रदीयते। माता पित्रा इति एकमेव सूत्रम् अत्र प्रदीयते। माता च पिता च पितरौ इति, माता पितरौ इति द्वन्द्वसमासः भवति। माता च पिता च पितरौ इति एकशेषः भवति। इति स्मर्तव्यं, तावदेव। प्रसिद्धम् उदाहरणं कालिदासस्य, वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ
पितरौ इति उपयुक्तं, मातापितरौ इति तेन न उपयुक्तं। मातापितरौ इति उपयुज्येत तदा श्लोकपूर्तिः न स्यात्, पुनश्च पदानि वर्धन्ति वर्धन्ते इति कृत्वा तेन न प्रयुक्तः। माता च पिता च एकशेषः तेन प्रयुक्तः, द्वन्द्वः न प्रयुक्तः। पदानां तत्र अभावः अपेक्षितः आसीत्। अस्तु इति अस्माभिः द्वन्द्वप्रकरणमपि यथा सूत्रानुगुणं लघुसिद्धान्तकौमुद्याः सूत्रानुगुणम् अस्माभिः पठितम्। अधुना एकमेव प्रकरणं न सम्यक्तया सूत्रानुगुणम् अभूत्, तदस्ति बहुव्रीहि। किञ्चित् कर्मधारयविषये अपि चिन्तयामः। तदनन्तरं मया एवं चिन्त्यते यत् प्रत्ययः विचारः अस्माभिः क्रियते, तेषु प्रत्ययेषु अस्माभिः क्रियापदैः सह केचन विशेषप्रत्ययाः भवन्ति, यथा सन्नन्तप्रत्ययाः, निजन्तप्रत्ययाः, यगन्तप्रत्ययाः, यङ्लुगन्तप्रत्ययाः। तेषां विषये किञ्चित् केनापि न बोध्यते तादृशानि रूपाणि, यत् किञ्चित् तस्य अपि अभ्यासं साधयामः। अस्तु, इतोपि केचन प्रश्नाः यदि भवन्ति चेत् पृच्छन्तु। Are we going to learn those chapters Subant, Tidant ityadi? Subanta and Tiganta, they are big chapters, so we'll try. Before that, there is one book, the first book of Sanskrit. It's very beautiful. There are 32 lectures sessions in that, and probably it is going to be simple in beginning stage, and you have learned very samasa, etc. So what is the special about that book? In that book, they have given words, regular words, which are very useful for spoken Sanskrit also, and for building our vocabulary also. First thing. Second thing, if you learn that book, you will be able to do Anvaya of any verse, because they have heard, they will be, while making sentences, while doing exercise, they will put words here and there. एंड एक्सरसाइज करते समय हमारा जॉब क्या होता है कि हमें क्रम से लगानी है, पहले कर्ता रखेंगे, बाद में कर्म लगाएंगे, बाद में करण लगाएंगे। तो उन्होंने प्रैक्टिस करने के लिए अलग से पहले क्रियापद देते हैं, बीच में क्रियापद देंगे, कभी कभी अंत में देंगे। तो दैट बुक विल बी वेरी हेल्पफुल टू गो थ्रू। सो probably we will take that first, then हम पदच्छेद तो कर लेते हैं, लेकिन अन्वय तो नहीं हो पाता है। अन्वय के लिए वो बहुत बढ़िया रहेगा, जिससे आप गीता वगैरह आप खुद ही समझ लेंगे, है ना। अभी तक हमने जब आपने करवाया था गीता के कई चैप्टर के अन्वय, तो पता चलता है कि वो सरल है, लेकिन जब अपने आप करने जाते हैं ना, तो अन्वय नहीं हो पाता है। जी। Where do we get that book? I have PDF. I will share with you all, and probably next we will take that. Okay. Sir, I have few questions, but regarding Bahuvrihi. Again, because it We will rejoin. Time is running out. Okay.